अथ प्रथमोऽध्यायः। हरिः ॐ गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा। गायत्री त्रिष्टुप् जगत्यनुष्टुप् सह बृहत्यश्रेहा ककुपसूचीभिः शाम्यान्तुत्वा द्विपदायाश्चतुक्पदास्त्रिपदायाश्च खट्पदाः विच्छन्दायाश्च सच्छन्दाः सूचीभिः शाम्यान्तुत्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदैव्याः पूर्वेषां पन्थामनुदृश्य धीरा अन्वाले वीरे रथ्यो नाशमेन्न। ॐ जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृतवन्ति विदथे क्षुधीराः यदपूर्वान् रक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु जसवान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन जग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजुगुखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तो सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वा निवयन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इव प्रतिष्ठां जदजिराञ्जविष्ठां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ तत्सत्।